सो सप्तसती माला मंत्र न्यासः अस्य स्त्री सप्तसती माला मंत्र राजस्य ब्रह्म विष्णु रुद्राः ऋषयः गायत्र उष्टिक अनुष्टुप छन्दांसि श्री महाकाली महालक्ष्मी महासरस्वत्यो देवतः रक्तदंतिका दुर्गा ब्राह्मर्यो बीजानि नंदा स्वाकांभरी भीमशक्तयः अग्नि वायु सूर्यस्तत्वानि ऋग यज सामवेद ध्यानानि श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे जपे विनियोगः। ओम खड्गिनी सूलिनी गौरा गदिनी चक्रिनी तथा संकिनी चापिनी बाणा मुसुंडी परिहायुधा अंगुष्ठाभ्यां नमः हृदयाय नमः। ओम शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घंटास्वनेन न पाहि चापद्यानि स्वनेन च रजनीभ्यां नमः शिरसे स्वाहा। ओम प्राच्यां रक्ष प्रतीच्यां च चंडिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी मध्यमाभ्यां नमः शिखायै वशट। ओम सौम्यानि यानि रूपाणि त्रैलोक्य म्यूट కొట్టడం ఎట్లా అమ్మది అమ్మ ఉమా కొంచెం మ్యూట్ కొట్టుకోండి తల్లి। सौम्यानि यानि रूपाणि त्रैलोक्य विचरन्ति ते यानि चात्यर्ध घोराणि त्रैरक्षास्मांस्तथा भुवम् अनामिकाभ्यां नमः कवचाय हूं। ओम खड्गशूलगदादीनि यानि शास्त्राणि ते अंबिके करपल्लव संगीनि त्रैरक्षां तैरस्मान् रक्ष सर्वतः कनिष्ठकाभ्यां नमः नेत्रत्रयाय वौषट। ओम सर्वस्वरूपे सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते करतल करपुष्टाभ्यां नमः अस्त्राय फट। ध्यानं खड्गं चक्र गदेषु चाव परिगान् शूलं भुसुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलस्यादुतिमास्य पाददशकां सेवे महाकालिकां यामत्सोत्सपिते हरौ कमलजौ हन्तुं मधुं कैटभम् अक्षस्रक्परुसं गदेषु कुलिसं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिञ्च चर्म जलजं घण्टां सुराभाजनं शूलं पाससुदर्शने च ददतीं हस्तै प्रसन्नाननां सेवे सैरिभमर्दिनीमिह लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि सप्तमुसले चक्रं धनुः सायकम् हस्ताब्जे ददतीं गणान्तविलसत् चित्तां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यादिनीम्। देवी महात्या दुर्गा सप्तशती प्रथम चरित्रम्। ओम नमश्चण्डिकायै अस्य श्री मंत्रात्मक सप्तशती प्रथम चरित्रस्य ब्रह्म ऋषिः गायत्री छन्दः श्री महाकाली देवताः रक्तदंतिका बीजं नंदा शक्तिः अग्निस्तत्वं ऋग्वेद स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथम चरित्र जपे विनियोगः। ध्यानं खड्गं चक्रगदेषु चापपरिगान् शूलं भुसुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलस्याद्युतिमास्य पाददशकां सेवे महाकालिकां यामत्सोत्सपिते हरौ कमलजौ हन्तुं मधुं कैटभम्। ओम मार्कण्डेय उवाच सावरिणी सूर्यतनयो यो मनुः कद्यतेष्टमः निशामया तदुत्पत्तिं
विस्तारात् गदतो मम महामायानुभावेन यथा मन्वन्तरादिपः स बभुवा महाभागः सावरिणीस्तनयोरवेः सारोचिषेन्तरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजाभू समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजः पुत्राणि वौरसान् बभूवु शत्रुवो भूपः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि सतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस् तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोसो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन कृतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनम् स तत्राश्रममद्राक्षित् द्विजवर्णस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तया तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्व्यैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ती सदा मदः मम वैरिव संज्ञातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्तन्यमहीभृताम् असम्यक् वयःशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितः सोऽति दुःखेन क्षयं कोसो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र सशोक इव कस्मात् त्वं दुर्मणा इव लक्ष्यसे इत्याकर्ण्यावचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच स तं वैश्यः प्रसयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिकां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमाभाग्यतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां
कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमम् अक्षेमं किं नु साम्प्रतम् कथं ते किं नु सद्वृत्ताः दुर्वृत्ताः किं नु मे सुताः राजोवाचः एर्निरस्तो भवां लुब्धैः पुत्रदाराभीर्दनैः तेषु किं भवतः स्नेहम् अनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिः स्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुण्येष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस् तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसो स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायम् यथार्हं तेन संविदम् उपविष्टो कतः काश्चित् चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवन् त्वामहं प्रष्टुम् इच्छामेकं वदस्व तत् दुःखाय यान्मे मनसः स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राजङ्गेष्वखिलेष्वपि जानतोऽपि यथा ज्ञास्य किमेतन्मुनिसत्तमा आयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तदोग्नितः स्वजनेन च संत्यक्तस् तेषु हार्दी तथाप्यति एवमेषा तदाहं च द्वावपत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि ममास्य चाभवत्येष विवेकान्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागा दिवाङ्गः प्राणिनः केचिद् रात्रा वन्दास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजः सत्यम् किं तु तेन हि केवलम् यतो हि ज्ञानिना सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां
मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यतान् पतङ्गान् साबुचंशुषु क्षणमोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मनुषा मनुजा व्याघ्रा साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि मम तावत्ते मोहगर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिणा तन्मात्रा विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनानपि चेतांसि देवी भगवती हि सा बलदा कृष्यमोहाया महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं स्तोतुमिच्छामि त्वत्तो ब्रह्मविदां वरा ऋषिरुवाच नित्यैवासा जगन्मूर्तिस् तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगते कार्णवीकृते अस्थिर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा त्वावसुरो घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रां ताम् एकाग्रहृदयः स्थितः विबोधनार्ताय हरिनेत्रकृतालयाम् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोर् अतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कार स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषतः त्वमेव सन्ध्या सावित्री
त्वं देवी जननी परा त्वयेतद्धार्यते विश्वम् त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वम् स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस् त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाणा भुसुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्त्वति सुन्दरी परापराणां परमात्वम् एव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सत्सत्त्वखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत् स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुं महेश्वरः शरीरग्रहणा अहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोत्तुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतो दुरादर्शाौ असुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य अन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रा सन्न्यासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस् तया मुक्तो जनार्दनः एकान्नवेहि शयनात् ततः सद्ददृशे च तौ मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुम् ब्रह्मणां जनितोद्यमौ समुत्थाया ततस्तभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरस्मत्तौ व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वद्यामवुभावपि किमेन्येन वरेणात्र यथा वद्धीवृतं मया ऋषिरुवाच
वञ्चिताभ्यामिति तथा सर्वमापोमयमु जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहीन यत्रोर्वी सलिलेन परिप्लुता ऋषुरुवाच तदेति उक्त्या भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैचिन्ने जगने शिरसीतयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते स्वस्ति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतः प्रणतां स्मृतां साङ्गायै सपरिवारायै सवाहनायै सायुधायै स्वशक्तिकायै सर्वालङ्कारभूषितायै वाग्भावबीजाधिष्ठात्र्यै श्रीमहाकाल्यै देव्यै श्रीमाता महाराज्ञी जय जया श्री शनिगा परमेश्वरी माता जय जया नमः पार्वती पतये हर हर महादेव शंभो शंकर जय जया।